धनचन्द्रां पातत्रयमध्यावा भूमे जनयन् देवैकः हरिः ओम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् हरिः ओम् कात्यायन्यै च विद्महे कन्याकुमारीश्च धीमहि तन्नो देवी प्रचोदयात् हरिः ओम् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् हरिः ओम् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो श्रीविष्णुः प्रचोदयात् हरिः ओम् महालक्ष्मीश्च विद्महे विष्णुपत्नीश्च धीमहि तन्नो श्रीलक्ष्मी प्रचोदयात् हरिः ओम् नन्दनन्दनाय विद्महे यशोदानन्दनाय धीमहि तन्नः श्रीकृष्णः प्रचोदयात् हरिः ओम् वृषभानुजायश्च विद्महे कृष्णप्रियायश्च धीमहि तन्नो श्रीराधा प्रचोदयात् हरिः ओम् अंजने नंदनाय विद्महे वायुपुत्राय धीमहि तन्नो श्री हनुमत प्रचोदयात् सेवन्तिकावकुलचम्पकपाटलाब्जे पुन्नागजातिकरभैर्यशालपुष्पे बिल्वप्रवालतुलसीदलमञ्जरेभे त्वां पूजयामि जगदेश्वर मे प्रसीद नानासुगन्धपुष्पाणि नाकालोद्भवानि च पुष्पाञ्जलिर्मया दत्ता गृहाण परमेश्वरा सांगाय सपरिवाराय सायुधाय शक्तिकाय सवाहनाय चरणकमलेश श्रीचन्द्रघण्टेति महामन्त्र पुष्पाञ्जलिं समर्पयामि। बोले अम्बे मात की, चंद्रघंटा मैया की, दिवाली मैया की।